इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः तिवारी। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी अद्य मध्याह्ने मध्यप्रदेशस्य जबलपुर नगरे 600-12,000 कोटि रूप्यकाणां विकास परियोजनानां उद्घाटनं शिलान्यासं च कृतवान्। मध्यप्रदेश प्रशासनेन वन विभागं विहाय सर्वेषु सर्वकारीय वृत्त्यवसरेषु महिलाभ्यः 35% आरक्षणस्य घोषणा विहिता। सिक्किम राज्यस्य मुख्यमंत्री पीएस तमांगः राज्ये वर्तमानायाः आपत्स्थितेः समीक्षायै राज्यस्य मुख्य सचिवेन वीबी पाठकेन अन्यैः च सह एकस्य उपवेशनस्य अध्यक्षतां कृतवान्। नॉर्वेजियन लेखकाय जॉन फॉसे इत्यस्मै साहित्यक्षेत्रे अस्य वर्षस्य नोबेल इत्याख्य पुरस्कारः प्रदत्तः। अपि च क्रिकेट प्रतिस्पर्धायां गुजराते पुरुषस्य एकदिवसीय विश्व चषक प्रतिस्पर्धा समारब्धा। प्रथमा प्रतिस्पर्धा अहमदाबादे इंग्लैंड न्यूजीलैंड देशयोर्मध्ये सम्प्रति प्रचलति। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी अद्य मध्याह्ने मध्यप्रदेशस्य जबलपुर नगरे 600-12,000 कोटि रूप्यकाणां विकास परियोजनानां उद्घाटनं शिलान्यासं च कृतवान्। राष्ट्राय समर्पितवान् च। इतः पूर्वं प्रधानमन्त्रिणा श्रीमता नरेन्द्रमोदिना भणितं यत् केन्द्रप्रशासनं राजस्थाने रेलमार्ग सम्बन्धित आधारभूत संरचनायाः विकासाय कार्यं विदधाति। राजस्थानस्य जोधपुरे तेन प्रोक्तं यत् केन्द्रं प्रत्येकस्मिन् क्षेत्रे तीव्रगत्या विकासाय कार्यं समाचरति। प्रधानमंत्री प्रावोचत् यत् रेल विकासाय राजस्थानाय 95 अर्बुद रूप्यकाणि आबंटितानि। एतत् विगत प्रशासनस्य वार्षिक सामान्य आयव्यय प्रपत्रात् भूयोपि 14 गुणात्मकं अधिकं वर्तते। प्रधानमंत्री निगदितवान् यत् स्वतंत्रतायाः अनन्तरं 14,000 वर्षं यावत् राजस्थाने प्रायशः 600 किलोमीटरात्मिकायाः रेलपट्टिकायाः विद्युतीकरणं जातं। तत्रैव विगतेषु 9 वर्षेषु 37,000 किलोमीटरात्मिकायाः रेलपट्टिकायाः विद्युतीकरणं सम्प्रति सञ्जातम्। मध्यप्रदेश प्रशासनेन वन विभागं विहाय सर्वेषु सर्वकारीय वृत्त्यवसरेषु महिलाभ्यः 35% आरक्षणस्य घोषणा विहिता। अवधेयं वर्तते यत् राज्ये महिलाभ्यः 35% आरक्षणं प्रदातुं मध्यप्रदेश लोकसेवा नियमावल्यां 97-19 इत्यस्यां, यस्यां महिलाः नियुक्त्यर्थं विशेष प्रावधानम् आसीत्, तस्यां संशोधनं मध्यप्रदेश प्रशासनेन कृतम्। मुख्यमंत्रिणा शिवराज सिंह चौहानेन सांप्रतिके समये आरक्षी पदेषु अन्येषु च सर्वकारीय पदेषु 35% रिक्तस्थानेषु महिलानां आरक्षणस्य घोषणा कृता आसीत्। मध्यप्रदेशः प्रथमं राज्यम् आसीत् यस्मिन् पंचायत नागरिकीय निर्वाचनेषु महिलाभ्यः 50% आरक्षणं क्रियान्वितं जातम्। सिक्किम राज्यस्य मुख्यमंत्री पीएस तमांगः राज्ये वर्तमानायाः आपत्स्थितेः समीक्षायै राज्यस्य मुख्य सचिवेन वीबी पाठकेन अन्यैः च सह एकस्य उपवेशनस्य अध्यक्षतां कृतवान्। मुख्य सचिवेन मुख्यमंत्रिणे सहायोद्धार कार्य पुनर्वास विषयेषु भारतीय सेनया संबंधित विभागैश्च सह समन्वयने राज्य प्रशासनेन विहितानां पदक्षेपाणां विषये सूचना प्रदत्ता। नॉर्वेजियन लेखकाय जॉन फॉसे इत्यस्मै साहित्यक्षेत्रे अस्य वर्षस्य नोबेल इत्याख्य पुरस्कारः प्रदत्तः। स्वीडिश अकादम्या संसूचितं यत् फॉसे इत्येषः प्रख्यातेषु नाट्यकारेषु अन्यतमो वर्तते। यः स्वीय गद्यात्मक प्रतिभायै ज्ञायते। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र, अपि च न्यूज ऑन ए आई आर इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमंत्री नरेन्द्र मोदी समुदीरितवान् यत् देशस्य सांस्कृतिक ज्ञाने वैविध्यं महतां साधूनां
शिक्षायाः समानमेव सूत्रेण संयोजितं वर्तते। एतत् एक भारत श्रेष्ठ भारत इत्येतस्य विशेष विचारं सबलीकरिष्यति। एकस्मिन् दृश्य संदेशे प्रधानमन्त्रिणा श्री रामलिंग स्वामी यः वल्लाल इति नामना ज्ञायते तस्य द्विशततमे जयन्त्यवसरे संबोधनं कृतम्। तेन प्रोदीरितं यत् वल्लालर महाभागः देशस्य सम्मानितेषु साधुषु अन्यतमो वर्तते, सहैव तस्य आध्यात्मिक दृष्टिः अद्यापि लक्षान् जनान् प्रेरयति। असौ अवदत् यत् वल्लार महाभागस्य प्रभावेन वैश्विक संगठनानि तस्य विचारेषु आदर्शेषु च कार्याणि सम्पादयन्ति। राष्ट्रीय शिक्षा नीतेः विषये प्रवदन् प्रधानमन्त्री कथितवान् यत् इयं नीतिः नवाचार अनुसंधान विकासैः सह संपूर्ण शैक्षणिक परिदृश्यं परिवर्तयति। अस्मिन् पवित्रावसरे प्रधानमन्त्री सर्वैः जनैः वल्लार महाभागस्य प्रेम दया न्यायानां संदेशं प्रसारयितुं आग्रहं कृतवान्। केन्द्रीय युव विषयक क्रीडा मंत्री अनुराग सिंह ठाकुरः अद्य छत्तीसगढ़स्य रायपुरे नेहरू युवा केन्द्र संगठनेन आयोजितस्य द्विदिवसीय राज्यस्तरीय युव महोत्सवस्य उद्घाटनं कृतवान्। कार्यक्रमं संबोधयन् मंत्री अकथयत् यत् भारतस्य नम्रशक्तिः इतोपि सुदृढा भवेत्। एतदर्थं क्रीडा संस्कृति चलचित्र जगतां माध्यमेन कार्यं भवितुम् अर्हति। श्री ठाकुरेण प्रशंसितं यत् चीननगरे प्रवर्तमानासु एशियाई क्रीडासु भारतीय क्रीडकानां श्रेष्ठ प्रदर्शनेन देशः गौरवम् अनुभवति। असौ युवभिः समावानं कृतवान् यत् ते पर्यावरण शिक्षा स्वास्थ्य स्वच्छता मद्यमुक्ति क्षेत्रेभ्यः एकं क्षेत्रं चिन्वन्तु, संकल्पमपि स्वीकुर्वन्तु यत् पञ्चविंशति वर्षाणि यावत् चयनित क्षेत्रे सकारात्मक परिवर्तनम् आनेतुं यथासंभव पदक्षेपम् उत्थापयिष्यन्ति। तेनोक्तं यत् यूनां योगदानेन भारतं 47.5 वर्षं यावत् विकसित राष्ट्रं भवितुं शक्यते। अस्मिन् महोत्सवे 500 युवानः भागं स्वीकुर्वन्ति। केन्द्रीय पृथ्वी विज्ञान मंत्री किरण रिजिजुः अद्य महाराष्ट्रस्य सतारा जनपदे स्थिते महाबलेश्वर क्षेत्रे उच्चतुङ्गतायाः मेघ भौतिकीय प्रयोगशालायाः भ्रमणं कृतवान्। इयं प्रयोगशाला पुणे नगरे भारतीयोष्ण कटिबंधीय ऋतु विज्ञान संस्थानस्य शाखारूपेण कार्यं निष्पादयति। केन्द्रमिदं मुख्यरूपेण प्राविट वृष्ट्या संबंधितानां मेघानां गतिविधीनां अध्ययनं करोति। यात्रावधौ मंत्रिणा रिजिजु इत्यनेन केन्द्रस्य विभिन्न विभागानां निरीक्षणं साधितम्। सहैव तेषां कार्यप्रणाली विषये अपि अधीतः। केन्द्रस्य परियोजना निदेशकेन डॉक्टर जी पांडीदुरई इत्यनेन तस्मै मंत्रिणे एतस्मिन् प्रायोगिक केन्द्रे प्रचल्यमाणानां शोधकार्याणां विषये सूचना प्रदत्ता। एतदनन्तरं श्री रिजिजुः केन्द्रे वैज्ञानिकैः समं अनौपचारिकीये वार्ताम् अपि कृतवान्। केन्द्रीयान्वेषण विभागेन मुंबई नगरे केन्द्रीय चलचित्र प्रमाण विभागस्य लोकसेवकान् समेत्य त्रयाणां अन्यानां सदस्यानां विरुद्ध्य प्रकरणमेकं पञ्जीकृतम्। केन्द्रीय अन्वेषण विभागानुसारेण एतेषु त्रयेषु जनेषु एकः जनः हिन्दीभाषायां भाषान्तरित चलचित्रस्य कृते सेन्सर प्रमाणपत्र वितरणाय 7 लक्ष रूप्यकाणाम् उत्कोचं प्राप्तुम् अन्यैः सह षड्यन्त्रं रचितवान्। स्पर्धायां गुजराते पुरुषस्य एकदिवसीय विश्व चषक प्रतिस्पर्धा अद्य समारब्धा। प्रथमा प्रतिस्पर्धा अहमदाबादे इंग्लैंड न्यूजीलैंड देशयोर्मध्ये सम्प्रति प्रचलति। इति वार्ताः।